मेवम् विद्वानमृतयः भवति नान्यः पन्था यदेन ना यज्ञमयचन्त देवाः तानि धर्माणि प्रथमान्यासन् ते अनागमचिमानः चन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसा अजायमानो बहुधा विजायते तस्य धीराः परिचारन्त्य मरीचीनाम् पदमिच्छन्ति वेथसः यो देवेभ्य आतपति यो देवाना पुरोषि पूर्व यो देवेभ्य जाता नमो ऋचा ब्राह्मणे ऋचं ब्राह्मण जनजंत तस्वशे ग्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्रानि अश्विनो अश्विनौ व्याप्तम् इष्टम् अमुम् मनिशाना रच्छञ्जोरावृणीमते गातुम् यज्ञाय गातुम् यज्ञपतते दैवी नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वजगादभ्येषजम् एवम् विद्वानमृतयः भवति नान्यः पन्था अजायमानो बहुधा विजायते तस्य धीराः परिचानन्तयो मरीचीनाम् पदमिच्छन्तु वेधसः यो देवेभ्य आतपति यो देवाना पुरोषितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्म ये ब्राह्मम् तस्य देवा असन्वशे ए। क्रीष्यते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्रानुरूपम् अश्विनौ व्याप्तम् इष्टम् मशाना अमुम् मशाना सर्पम् मनिशाना तच्छोरावृणीमते गातुम् जज्ञाय गातुम् जग्पतजे दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातभेषजम्